मेद्धस्तोकाय तोकाय मेद्धस्तनुष्वतनुष्वमेद्धस्तोकाय मेद्धस्तोकाय तोकाय मेद्धो मेद्धस्तोकाय तनयाय तनयाय तोकाय मेद्धो मेद्धस्तोकाय तनयाय तोकाय तनयाय तोकाय तोकाय तनयाय मृणय मृणय तनयाय तोकाय तोकाय तनयाय मृणय तनयाय मृणय मृणय तनयाय तनयाय मृणय वृक्षे परमे परमे वृक्षायुधं वृक्षायुधमायुधं वृक्षे वृक्षायुधं निधाय निधायायुधं वृक्षे वृक्षायुधं निधाय आयुधं निधाय निधायायुधमायुधं निधाय कृत्यं कृत्यं निधायायुधमायुधं निधाय कृत्यं निधाय कृत्यं कृत्यं निधाय निधाय कृत्यं वसानो वसानः कृत्यं निधाय निधाय कृत्यं वसानः निधायेति निधाय कृत्यं वसानो वसानः कृत्यं कृत्यं वसानः वसानः कृत्यं कृत्यं वसानः वसानो वसान आचर तदा वसानो वसान आचर आचर चराचर विनाकं विनाकं चराचर विनाकं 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 चरचर विनाकं बिभ्रत् बिभ्रत् विनाकं चरचर विनाकं बिभ्रत् विनाकं बिभ्रत् बिभ्रत् विनाकं विनाकं बिभ्रदा बिभ्रत् विनाकं विनाकं बिभ्रदा बिभ्रत् बिभ्रदा गहि गह्या बिभ्रत् बिभ्रदा गहि गहि गह्या गहि गहीति गहि विलोहित विलोहित विकिरित विकिरित विलोहित नमो नमो विलोहित विकिरित विकिरित विलोहित नमः विलोहित नमो नमो विलोहित विलोहित नमस्ते ते नमो विलोहित विलोहित नमस्ते नमस्ते ते नमो नमस्ते अस्तु ते नमो नमस्ते अस्तु अस्तु ते अस्तु भगवो भगवो अस्तु ते अस्तु भगवः भगवो भगवो अस्तु भगवः इति भगवास्ते तेजास्ते सहस्रं सहस्रं तेजास्ते सहस्रं सहस्रकं सहस्रं ते सहस्रकं हेतयो हेतयः सहस्रं ते सहस्रकं हेतयः सहस्रकं हेतयो हेतयः सहस्रकं सहस्रकं हेतयोऽन्यमन्यकं हेतयः सहस्रकं सहस्रकं हेतयोऽन्यं हेतयोऽन्यमन्यकं हेतयो हेतयोऽन्यमस्पदस्पदन्यकं हेतयो हेतयोऽन्यमस्पद अन्यमस्पदस्पदन्यमन्यमस्पन्यन्यस्पदन्यमन्यमस्पन्नि अस्पन्निन्यस्पदस्पन्निमवन्तु भवन्तु न्यस्पदस्पन्निमवन्तु निमवन्तु निमवन्तु तास्ताववन्तु निमवन्तु तास्ताववन्तु भवन्तु सहस्राणि सहस्रदा सहस्रदा सहस्राणि सहस्राणि सहस्रदा बाहुवो सहस्रदा सहस्राणि सहस्राणि सहस्रदा बाहुवो सहस्रदा बाहुवो सहस्रदा सहस्रदा बाहुवो स्तवतम बाहुवो सहस्रदा सहस्रदा बाहुवो स्तव सहस्रधेति सहस्राधा बाहुवो स्तवतम बाहुवो बाहुवो स्तव हेतयो हेतयस्तव बाहुवो बाहुवो स्तव हेतयः हेतयो हेतयस्तव तव हेतयः हेतय इति हेतयः सामीशान ईशानस्ता सान्ता सामीशानो भगवो भगव ईशानस्ता सान्ता सामीशानो भगवः ईशानो भगवो भगव ईशान ईशानो भगवः पराचीना पराचीना भगव ईशान ईशानो भगवः पराचीना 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 भगवो भगवः पराचीना मुखा मुखा पराचीना भगवो भगवः पराचीना मुखा इति भगवः मुखा मुखा पराचीना पराचीना मुखा कृति कृति मुखा पराचीना पराचीना मुखा कृति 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 मुखा मुखा कृति कृति सहस्राणि सहस्रशः सहस्रशः सहस्राणि सहस्राणि सहस्रशो ये सहस्रशः सहस्राणि सहस्राणि सहस्रशो ये सहस्रशः सहस्रशो ये रुद्रा रुद्रा ये सहस्रशः सहस्रशो ये रुद्रा सहस्रश इति सहस्रशः ये रुद्रा रुद्रा ये रुद्रा रुद्रा ये रुद्रा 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 भोम जाम रुद्रा रुद्रा भोम जाम सहस्रयोधने सहस्रयोधने तेषां सहस्रयोधने वामहस्तयोधने तेषां
सहस्रयोजने वा सहस्रयोजने वावसहस्रयोजने सहस्रयोजने वधन्वानि धन्वान्यवसहस्रयोजने सहस्रयोजने वधन्वानि सहस्रयोजन इति सहस्रयोजने अवधन्वानि धन्वान्यवावधन्वानि धन्वसि धन्वसि धन्वान्यवावधन्वानि धन्वसि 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 धन्वानि धन्वानि धन्वसि धन्वसीति धन्वसि अस्मिन् महति महत्यस्मिन् अस्मिन् महत्यन्नवे नवे महत्यस्मिन् अस्मिन् महत्यन्नवे महत्यन्नवे नवे महति महत्यन्नवे परिच्छेन् परिच्छेन् नवे महति महत्यन्नवे परिच्छेन् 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 नवे नवे परिच्छे भवा भवा अन्तरिक्षेन् नवे नवे अन्तरिक्षे भवा अन्तरिक्षे भवा भवा अन्तरिक्षेन् परिच्छे भवा अध्यधि भवा अन्तरिक्षेन् परिच्छे भवा अध्यधि भवा भवा अधीत्यधि नीलग्रीवाश्चितिकण्ठा नीलग्रीवा नीलग्रीवाश्चितिकण्ठा सर्वा सर्वाश्चितिकण्ठा नीलग्रीवा नीलग्रीवाश्चितिकण्ठा सर्वा नीलग्रीवा सर्वा सर्वाश्चितिकण्ठा सर्वा सर्वाश्चितिकण्ठा सर्वा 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 अधः क्षमाधराः क्षमाधरा अधः सर्वा सर्वा अधः क्षमाधराः क्षमाधराः क्षमाधरा अधोधः क्षमाधराः इति क्षमाधराः नीलग्रीवाश्रिकण्ठा नीलग्रीवा नीलग्रीवाश्रिकण्ठादिवं श्रीकण्ठा नीलग्रीवा नीलग्रीवाश्रिकण्ठादिवम् नीलग्रीवा इति नीलग्रीवाः श्रीकण्ठादिवं श्रीकण्ठा श्रीकण्ठादिवं रुद्रा रुद्रादिवं श्रीकण्ठा श्रीकण्ठादिवं रुद्रा इति श्रीकण्ठा रुद्रा रुद्रादिवं रुद्रा उपस्थिता उपस्थिता रुद्रादिवं रुद्रा उपस्थिता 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 रुद्रा रुद्रा उपस्थिता वृक्षेषु वृक्षेषु देवे वृक्षेषु तस्मिञ्जरा सस्मिञ्जरा वृक्षेषु वृक्षेषु तस्मिञ्जरा तस्मिञ्जरा सस्मिञ्जरा वृक्षेषु वृक्षेषु तस्मिञ्जरा नीलग्रीवा नीलग्रीवा सस्मिञ्जरा वृक्षेषु वृक्षेषु तस्मिञ्जरा नीलग्रीवा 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 सस्मिञ्जरा सस्मिञ्जरा नीलग्रीवा विलोहिता विलोहिता नीलग्रीवा सस्मिञ्जरा सस्मिञ्जरा नीलग्रीवा विलोहिता नीलग्रीवा विलोहिता विलोहिता नीलग्रीवा नीलग्रीवा विलोहिता नीलग्रीवा इति नीलग्रीवाः विलोहिता इति मे लोहिताः ये भूतानां भूतानां ये ये भूतानामधिपतयोऽधिपतयो भूतानां ये ये भूतानामधिपतयः भूतानामधिपतयोऽधिपतयो भूतानां भूतानामधिपतयो विशिखासो विशिखासोऽधिपतयो भूतानां भूतानामधिपतयो विशिखासः अधिपतयो विशिखासो विशिखासोऽधिपतयो अधिपतयो विशिखासः कवर्तिनः कवर्तिनो विशिखासोऽधिपतयो अधिपतयो विशिखासः कवर्तिनः इत्यधिपतयः विशिखासः कवर्तिनः कवर्तिनो विशिखासो विशिखासः कवर्तिनः विशिखास इति मे शिखासः इति कवर्तिनः ये अन्नेष्वन्नेषु ये ये अन्नेषु विविध्यन्ति विविध्यन्त्यन्नेषु ये ये अन्नेषु विविध्यन्ति अन्नेषु विविध्यन्ति विविध्यन्त्यन्नेष्वन्नेषु विविध्यन्ति पात्रेषु पात्रेषु विविध्यन्त्यन्नेष्वन्नेषु विविध्यन्ति पात्रेषु विविध्यन्ति पात्रेषु पात्रेषु विविध्यन्ति विविध्यन्ति पात्रेषु पिबतः पिबतः पात्रेषु विविध्यन्ति विविध्यन्ति पात्रेषु पिबतः विविध्यन्ति मे विविध्यन्ति पात्रेषु पिबतः पिबतः पात्रेषु पात्रेषु पिबतो जनान् जनान् पिबतः पात्रेषु पात्रेषु पिबतो जनान् पिबतो जनान् जनान् पिबतः पिबतो जनान् जनानिति जनान् पथां पथां ये ये पथां पथिरक्षयः पथिरक्षयः पथां ये ये पथां पथिरक्षयः पथां पथिरक्षयः पथिरक्षयः पथां पथां पथिरक्षय ऐलवृता ऐलवृता पथिरक्षयः पथां पथां पथिरक्षय ऐलवृता ऐलवृता पथिरक्षयः पथिरक्षय ऐलवृता यज्ञो यज्ञ ऐलवृता पथिरक्षयः पथिरक्षय ऐलवृता यज्ञः पथिरक्षय इति पथिरक्षयः ऐलवृता यज्ञो यज्ञ ऐलवृता ऐलवृता यज्ञः यज्ञः इति यज्ञः तीर्थानि तीर्थानि ये ये तीर्थानि प्रचलन्ति प्रचलन्ति तीर्थानि ये ये तीर्थानि प्रचलन्ति तीर्थानि प्रचलन्ति प्रचलन्ति तीर्थानि तीर्थानि प्रचलन्ति सकामन्तः सकामन्तः प्रचलन्ति तीर्थानि तीर्थानि प्रचलन्ति सकामन्तः सकामन्तः
सुगावन्तः प्रचरन्ति सुगावन्तो निषङ्गिणानि शङ्गिणः सुगावन्तः प्रचरन्ति सुगावन्तो निषङ्गिणः प्राचरन्ति सुगावन्तो निषङ्गिणानि शङ्गिणः सुगावन्तः सुगावन्तो निषङ्गिणः सुगावन्त इति सुगावन्तः निषङ्गिण इति निषङ्गिणः एतावन्त एतावन्तो येन एतावन्तश्चैतावन्तो येन एतावन्तश्च एतावन्तश्चैतावन्त एतावन्तश्च भोजागुं सौभोजागुं सश्चैतावन्त एतावन्तश्च भोजागुं भोजागुं सौभोजागुं सश्च भोजागुं सश्च भोजागुं सश्च भोजागुं सश्च भोजागुं सश्च भोजागुं सौभोजागुं सश्च दिशो दिशश्च भोजागुं सौभोजागुं सश्च दिशः दिशो दिशश्च दिशो रुद्रा रुद्रा दिशश्च दिशो रुद्राः रुद्राविदस्थिरे विदस्थिरे रुद्रादिशो दिशो रुद्राविदस्थिरे रुद्राविदस्थिरे विदस्थिरे रुद्रा रुद्राविदस्थिरे इति वेकस्थिरे तेषां सहस्रयोजने सहस्रयोजने तेषां सहस्रयोजने वामसहस्रयोजने तेषां सहस्रयोजने वामसहस्रयोजने सहस्रयोजने वधन्वानि धन्वान्यवसहस्रयोजने सहस्रयोजने वधन्वानि सहस्रयोजन इति सहस्रायोजने धन्वानि तन्मसि तन्मसि धन्वान्यवापधन्वानि तन्मसि धन्वानि तन्मसि तन्मसि धन्वानि धन्वानि तन्मसि तन्मसीति तन्मसि नमो रुद्रेभ्यो रुद्रेभ्यो नमो नमो रुद्रेभ्यो जय जय रुद्रेभ्यो नमो नमो रुद्रेभ्यो जय रुद्रेभ्यो जय जय रुद्रेभ्यो रुद्रेभ्यो जय पृथिव्यां पृथिव्यां जय रुद्रेभ्यो रुद्रेभ्यो जय पृथिव्यां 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 जय जय पृथिव्यां जय जय पृथिव्यां जय जय पृथिव्यां अंतरिक्षे जय पृथिव्यां पृथिव्यां जय अंतरिक्षे अंतरिक्षे जय जय अंतरिक्षे जय जय अंतरिक्षे जय जय अंतरिक्षे जय अंतरिक्षे जय जय अंतरिक्षे अंतरिक्षे जय दिवि दिवि जय अंतरिक्षे अंतरिक्षे जय दिवि दिवि जय जय दिवि जय शां दिवि जय जय दिवि जय शां दिवि दिवि जय शावन्नवन् जय शां दिवि दिवि जय शावन्नम् जय शावन्नवन् जय शां जय शावन्नं वातो वातोन्मयं जय शां जय शावन्नं वातः वातो वातोन्नवन्नं वातो वर्षं वर्षं वातोन्नवन्नं वातो वर्षं वातो वर्षं वर्षं वातो वातो वर्षमिषवैषवो वर्षं वातो वातो वर्षमिषवः वर्षमिषवो वर्षं वर्षमिषवस्ते हस्ते धरिषवो वर्षं वर्षमिषवस्ते हस्ते हस्ते धरिषवैषवस्ते दशदशते धरिषवैषवस्ते दशदशतेभ्यो दश प्राचेभ्यस्तेभ्यो दश दश दक्षिणा दक्षिणा दश दश दक्षिणा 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 दश दक्षिणा दश दक्षिणा दश दक्षिणा दक्षिणा दश प्रदेजे दश दक्षिणा दक्षिणा दश प्रदेजे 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 दश प्रदेजे दश प्रदेजे दश प्रदेजे दश प्रदेजे प्रदेजे दशोदेजे दुदेजे दश प्रदेजे प्रदेजे दशोदेजे दशोदेजे उदेजे दशोदेजे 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 उदेजे दशोद्धा ओद्धा दशोदेजे उदेजे दशोद्धा वस्तन
यजामहे सुगन्धिं अम्बकम् यजामहे सुगन्धिं सुगन्धिं यजामहे यजामहे सुगन्धिं पुष्टिवर्धनं पुष्टिवर्धनं सुगन्धिं यजामहे यजामहे सुगन्धिं पुष्टिवर्धनं सुगन्धिं पुष्टिवर्धनं पुष्टिवर्धनं सुगन्धिं सुगन्धिं पुष्टिवर्धनं सुगन्धिमिति सुगन्धिं पुष्टिवर्धनमिति पुष्टिवर्धनं उत्पादकमिदेवोत्पादकमुत्पादकमिव बन्धनात् बन्धनादिवोत्पादकमुत्पादकमिव बन्धनात् बन्धनादिवेव बन्धनात् मृत्योन्मृत्योत् बन्धनादिवेव बन्धनात् मृत्योत् मृत्योत् बन्धनात् बन्धनात् मृत्योर्मुक्षेण मुक्षेण मृत्योत् बन्धनात् बन्धनात् मृत्योर्मुक्षेण मुक्षेण मुक्षेण मृत्योत् मृत्योर्मुक्षेण मा मुक्षेण मृत्योत् मृत्योर्मुक्षेण मा मुक्षेण मा मुक्षेण मुक्षेण मामृतान् मृतान् मा मुक्षेण मुक्षेण मामृतान् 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 तस्मै रुद्राय रुद्राय हस्मा विवेश विवेश तस्मै रुद्राय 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 तस्मै रुद्राय नमो नमो रुद्राय तस्मै रुद्राय नमः रुद्राय नमो नमो रुद्राय रुद्राय नमो अस्तु नमो रुद्राय रुद्राय नमो अस्तु नमो नमो अस्तु शंत चशकुं शन्तवे मे चशकुं शन्तवे
द्रविणञ्च तद्रविणं मे मे द्रविणञ्च द्रविणञ्च तद्रविणं द्रविणञ्च मे मे तद्रविणं द्रविणञ्च मे मे जन्ता जन्ता मे मे जन्ता जन्ता मे जन्ता च मे जन्ता मे जन्ता च जन्ता जन्ता च मे जन्ता जन्ता च मे धत्ता धत्ता मे धत्ता धत्ता मे धत्ता च धत्ता मे धत्ता च धत्ता धत्ता च मे धत्ता धत्ता च मे क्षेमः क्षेमो मे च मे क्षेमः क्षेमः क्षेमो मे क्षेमश्च क्षेमो मे क्षेमश्च क्षेमः क्षेमश्च मे क्षेमः क्षेमश्च मे सधर्मे मे सतिः धतिर्मे धतिश्च धतिर्मे धतिश्च धतिश्च मे धतिश्च मे विश्वं विश्वं मे विश्वं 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 मे विश्वं विश्वं मे विश्वं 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 मे विश्वं विश्वं मे महो महो मे महः महो महो मे महश्च महो मे महश्च महश्च महो महस्त मे महो महस्त मे संवित् संविन् मे संवित् संवित् संविन् मे संवित् संविन् मे संवित् संवित् संविच्च मे संवित् संविच्च मे संवित् संवित् मे ज्ञात्रं ज्ञात्रं मे ज्ञात्रं मे ज्ञात्रं ज्ञात्रं मे ज्ञात्रं ज्ञात्रं मे ज्ञात्रं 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 च मे ज्ञात्रं ज्ञात्रं च मे सोर्मे मे सोर्मे सोश्च सोर्मे सोश्च सोष्ट मे सोष्ट मे प्रसो प्रसोर्मे प्रसो प्रसो प्रसोर्मे प्रसोष्ट प्रसोर्मे प्रसोष्ट प्रसो प्रसोष्ट मे प्रसो प्रसोष्ट मे प्रासो शीलं मे शीलं मे शीलकुं शीलं मे शीलं च शीलं मे शीलं च शीलकुं शीलं च मे शीलकुं शीलं च मे मे लयो लयो मे लयः लयो मे लयश्च लयो मे लयश्च लयश्च लयो लयश्च मे लयो लयश्च मे मरुतं मे मरुतं च दत्तं मे मरुतं च दत्तमृतं च मे दत्तमृतं च मे मृतमृतं मे मृतं मृतमृतं मे मृतं च चामृतं मे मृतं च मृतं च चामृतमृतं च मे चामृतमृतं च मे लक्ष्मं मे लक्ष्मं लक्ष्मं मे लक्ष्मं तथा लक्ष्मं मे लक्ष्मं च लक्ष्मं तथा लक्ष्मं लक्ष्मं च मे लक्ष्मं लक्ष्मं च मे तमे नामयत नामयन् मे तथा मे नामयत् नामयत नामयन् मे नामयच्च नामयन् मे नामयच्च नामयत् तथा नामयत नामयच्च मे च नामयत नामयच्च मे तमे जीवातुं मे तमे जीवातुः जीवातुं मे जीवातुश्च जीवातुं मे जीवातुश्च जीवातुश्च मे जीवातुश्च मे तमे दीर्घायुत्वं दीर्घायुत्वं मे दीर्घायुत्वं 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 मे दीर्घायुत्वं च दीर्घायुत्वं मे दीर्घायुत्वं च दीर्घायुत्वं च दीर्घायुत्वं दीर्घायुत्वं च मे दीर्घायुत्वं दीर्घायुत्वं च मे दीर्घायुत्वं दीर्घायुत्वं मे तमेन मित्रमनमित्रं मे तमेन मित्रमनमित्रं मे मित्रं च चानमित्रं मे मित्रं च मित्रं च चानमित्रमनमित्रं च मे चानमित्रमनमित्रं च मे तमे भयमभयं मे तमे भयं मे भयमभयं मे भयं तथा भयं मे भयं तथा भयमभयं च मे च भयमभयं च मे तमे सुखं सुखं मे तमे सुखं सुखं मे सुखं च सुखं मे सुखं च सुखं सुखं च मे सुखं सुखं च मे सुखं मे तमे शरणं शरणं मे तमे शरणं शरणं मे शरणं च शरणं मे शरणं च शरणं च शरणं शरणं च मे शरणं शरणं च मे तमे सोषा सोषा मे तमे सोषा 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 मे सोषा च सोषा मे सोषा च
शोभाजी